विशेषतः संस्कृतभाषायां रचनादृष्ट्या पदानां द्वैविध्यं भवति इति ज्ञायते एव। एतत् अत्र न दर्शनं भवेत्, तदपि शोभनमेव आसीत्, परन्तु मया अत्र प्रदर्शितं वर्तते। शब्दानां विकारिभेदेन अविकारिभेदेन च शब्दानां द्वैविध्यं भवति। तत्र विकारी इत्युक्ते पदानां यत्र रूपायनं भवति, रूपपरिवर्तनं भवति, स्वरूपतः अपि विकारभावं प्राप्नुवन्ति। अतः एतादृशानि पदानि बेवन्ति सन्ति विकारिणी इति उच्यन्ते। भवन्तः जानन्ति एव यानि च पदानि पुनः विकारभावं नैव गच्छन्ति तानि पदानि अव्यवन्ति सन्ति अविकारिणी इति उच्यन्ते। एतानि अविकाराणि पदानि एव संस्कृतभाषायाम् अव्ययपदेन समादृतानि सन्ति। अब इदानीं मीनराजिकारी महोदयस्य शब्दः श्रूयमाणः अस्ति अत्र अतः परम पाणिनीय सिद्धांत अनुसारेण तानि अव्ययपदानि प्राय पञ्चविधानि दृश्यन्ते। तानि स्वरादिनिपातम् अव्ययम् इति सूत्रेण स्वरादीनि निपातपदानि च तत्र गृहीतानि। एवमेव परिगणितपद्धितप्रत्ययान्तानि इत्युक्ते अव्ययपदानि इत्युक्ते तद्धितस्थ सर्वविभक्ति इति सूत्रेण विहितानि, तथा च परिगणितकृत् प्रत्ययान्तानि इत्युक्ते त्वातो शुन् कशुनः कृण्वेजन्त इति सूत्राभ्यां प्रदर्शितानि कृत् प्रत्ययान्तानि पदानि तत्र गृह्यन्ते। एवमेव अव्ययीभावसमासेन निष्पन्नानि पदानि अपि अव्ययत्वेन गृहीतानि वर्तन्ते। तत्र निपातपदेन च चार्थे द्वन्द्व चादयोषत्वे इत्यनेन विहिता इत्यस्मिन् सूत्रे समागतः निपातः अत्र विशुद्ध निपात निपातपदेन अत्र गृहीता वर्तन्ते। एवमेव गत्युपसर्गकसंज्ञका निपात इत्यनेन उपसर्गसंज्ञका, अनि एवमेव गतिसंज्ञका निपाता इत्युक्ते तत्र उर्यादय साक्षात् प्रवृत्तिनि आदि इत्यादि सूत्रैः प्रदर्शिता निपातः वर्तन्ते। एवमेव कर्मप्रवचनीयसंज्ञकाः निपातः अपि वर्तन्ते। तथैव एतत् अतिरिक्ता वैदिका निपाताश्च केचन दृश्यन्ते। तथा च अर्थदृष्ट्या अपि पदानाम् अव्ययपदानां पदविभागः आधुनिकजगति अथवा भाषारीति भाषा संस्कृतभाषातिरिक्त अन्यभाषायाम् अर्थदृष्ट्या अपि अव्ययपदानां विभागः विहितो वर्तते। प्रायशः अत्र पाणिनीय अर्थविभागं पाणिनीयपदविभागं परित्यज्य इदानीं नेपाली आदि भाषायां यथा गृह्यते तेषां किञ्चित् अत्र निदर्शनरूपेण मया अत्र परिकल्पितं वर्तते। एवमेव सर्वतः पूर्वं विशेषणरूपाणि अव्ययपदानि इति कृत्वा तत्र यत्र क्रियापदानां काल स्थान रीति परिमाणादिकं च विशेषयन्ति तानि पदानि क्रियाविशेषणरूपाणि अव्ययानि भवन्ति। इत्युक्ते अव इदानीं कालरूपेण अत्र कालवाचकानि अव्ययपदानि इदानीं अभ्यासं कर्तुं वयं प्रारम्भं कुर्मः। एतदर्थं क्वचन द्वौ अभ्यास कर्तारौ अपि उपस्थितौ भवेताम् तर्हि
उत्तमा भवेत इति अहम् मन्ये। द्वयोः अनम्यूट यदि इति कृत्वा ताभ्यां सह एमराइज माध्यमेन अत्र आगच्छतु। तत्र जीवन महोदय प्रवेशयतु। इच्छुक भवेत् शास्त्री कक्षा समुत्तीर्ण भवेत् शास्त्री कक्षा मध्यान भवेत् चेत् सुकरं भवेत् इति मन्ये सर्वेभ्यः। कुमार सिग्देल आम कुमार न कोपि जाने यदि अन्य न आगच्छेयु चेत् पुष्पराजः पुष्पराजेन सह वार्तालापः कर्तुं शक्यते एव। पुष्पराज मां श्रुणोति? श्रुतवान् गुरु। पुष्पराज श्रुणोमि। इदानीं परस्परं संवादेन अव्ययपदानाम् अभ्यासं कुर्मः। वाक्यनिर्माणं कुर्मः। इदानीम् अत्र मया लिखितं यदा कदा तदा सदा सर्वदा एकदा कदाचित् एतानि कालवाचकानि अव्ययपदानि वर्तन्ते। एतेषाम् अभ्यासः वाक्येषु प्रयोगः स्यात् इति धिया अत्र विहितं वर्तते। अत्र सर्वतः पूर्वं एकदा इति अव्ययं वर्तते। एकदा इति पदं वर्तते। एकदा इति कृत्वा वाक्यनिर्माणं कुर्मः। एकदा इत्यस्य क अर्थः एकस्मिन् काले कदाचित् अत्र वर्तते। एकस्मिन् काले इति इत्यस्य अर्थः अस्ति। एकदा इति कृत्वा वाक्यनिर्माणं कुर्मः। एकदा सुरेश नाम छात्र आसीत्। एकदा सुरेश नाम छात्र आसीत्। पुनः एकदा इति प्रायशः सर्वैः अभ्यासं कुर्वन्तु। एकदा इति कृत्वा एकम् एकं वाक्यनिर्माणं भवन्तः मनसि तत्रैव कुर्वन्तु। एकदा इति कृत्वा तथैव कदाचित् काठिन्ये अनुभूते नेपाली भाषाया अपि वक्तव्यं गुरुणा प्रयासः विधास्यते। एकदा इत्यस्य एकपटक इति एकस्मिन् काले कदाचित्। एकदा अहं वाराणसीं गतवान्। एकदा अहं वाराणसीं गतवान्। कदाचित् एवमेव। कदाचित् कुनै समयमा कदाचित् इति कृत्वा वाक्यनिर्माणं स्यात्। कुमारमहोदय कुमार मां शृणोति वा? कुमार न शृणोति। तस्य अन्म्यूट् विहितः इति राजेशकोयिरालामहोदयेन स्थापनं कृतं। राजेशकोयिरालामहोदयेन अत्र आगच्छन्तु। राजेशकोयिरालामहोदय वदतु। राजेशकोयिराला कदाचित् इति कृत्वा वाक्यनिर्माणं विधेयं भवतः। तत्र राजेशकोयिराला अयं पिण्डेश्वरस्य छात्रः अस्ति। ओम पिण्डेश्वरस्य छात्रः अस्मि। ओम मया दृष्टः भवेत्। कदाचित् विपणिं गच्छामि। कदाचित् विपणिं गच्छति। गच्छामि। अस्तु। यदा अस्माकं कृते गच्छामि। अस्तु। यदा इति कृत्वा यदा जब यदा इत्यस्य अर्थः जब इत्युक्ते अहं यदा कदा यत्र तत्र भ्रमामि। यदा कदा इत्युक्ते यदा यत्र तत्र भ्रमामि करोतु। यदा कदा अहमपि गृहे संस्कृतं वदामि तदा इति वाक्यं तदा इति अव्ययं पृथक् अव्ययं वर्तते। तेन सह वाक्यनिर्माणं करोतु। तदा
किम संस्कृतम सर्वे अवगच्छन्ति जानन्ति बदा त्यति बेला ओम बदा त्यतिखेर त्यति बेला ओम यदा गृहे संस्कृतम यदा कदा संस्कृतम उच्यते तदा किम सर्वे संस्कृतम जानन्ति उत्तमा जानन्ति सर इति जानन्ति वाक्य निर्माणम करो तू वो वाक्य निर्माणम करो यदि तदा यदा कदा एव संस्कृत उच्चारयन्ति चेत् ते न जानन्ति तदा न जानन्ति ते सदा ते संस्कृतम वक्तुम न जानन्ति न पारयन्ति न अवगच्छन्ति न पारयन्ति सदा तेनैव सह इत्युक्ते मया तत्रैव योजितः वर्तते सर्वदा सदा सर्वदा इति प्रसिद्ध एव प्रसिद्धानि पदानि एव तत्र संस्कृते सर्वदा सदैं इत्युक्ते सर्वदा इति कृत्वा वाक्यनिर्माणं स्यात् एकेन लिखितं अहं सर्वदा भगवतः ध्यायामि सर्वतः सर्वदा भगवन्तं ध्यायामि किं करोमि अहं सर्वदा अहं सर्वदा नेपाल्यां एव वदामि तर्हि अन्येषामपि अस्थापितमत्र अस्तु अन्येषामपि अस्थापितमत्र बलराम सिग्देल महाभागेन अस्तुत्थापितम् अस्तु अस्तुत्थापनं कृतम् इदानीम् इदानीम् इति कृत्वा वाक्यनिर्माणं स्यात् इदानीं पश्चात् किञ्चित् समय दास्यते भो गुरोः नमो नमः नमो नमः इदानीं वयं सर्वे संस्कृतं इदानीं वयं सर्वे संस्कृतं पठामः इदानीं एवमेव उत्तमम् अस्ति अधुना इति कृत्वा निर्माणम् अधुना अधुना सम्प्रति साम्प्रतम् इत्युक्ते अहिले अधुना संस्कृत अधुना अधुना संस्कृत भाषा प्रशिक्षणं चलति अस्तु उत्तमम् उत्तम प्रयास सम्प्रति सम्प्रति कृत्वा सम्प्रति अहिले सम्प्रति विश्वे कोरोना कोविड 29 इति जीवाणुना ग्रस्त अस्ति क्रूराणु विसूचिका वर्तते विसूचिका महामारी सम्प्रति क्रूराणु विसूचिका वर्तते सम्प्रति वयं कोरोनया ग्रसिता क्रूराणु भयेन ग्रस्ता स्म अस्तु उत्तमम् अस्ति साम्प्रतम् इति साम्प्रतम् इत्यस्य वाक्यनिर्माणं करोतु राजेश अस्ति वा नैव बलराम सिग्देल महाभाग अस्ति बलराम सिग्देल महोदय उच्यतां साम्प्रतम् साम्प्रतम् इत्यस्य कः अर्थ साम्प्रतम् आज अहिले आज अहिले भन्ने अर्थ हो अस्तु साम्प्रतम् साम्प्रतम् अत्र कतिजना उपस्थिता वर्तन्ते साम्प्रतम् सप्तपञ्चाशदुत्तर एकशतं जनाः समुपस्थिताः सन्ति एवमेव अद्य अद्य आज अद्य अद्य क भाषर अस्ति अद्य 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 भौमवासर अस्ति अस्ति अद्य भौमवासर अस्ति यः क वासर अस्ति यः सोमवासर अस्ति अस्ति कि आसीत् यः सोमवासर आसीत् आसीत् श्वः क वासर भविष्यति श्वः ज्ञवासर बुधवासरः
श्वः बुधवासरः भविष्यति। परश्वः कवासरः भविष्यति? परश्वः गुरुवासरः भविष्यति। भविष्यति यः इत्युक्ते यथा श्वः परश्वः भवति तथैव यः परह्यः इत्यपि भवति। परह्यः यः सोमवासरः आसीत् परह्यः कः वासरः आसीत्? परह्यः रविवासरः आसीत्। परह्यः रविवासरः आसीत्। सर्वे सर्वेपि अत्र अभ्यासं कुर्वन्तः स्युः इति अहं मन्ये। सर्वेपि अत्र समुपस्थिताः ये सन्ति ते स्वकीये स्थाने स्वयमेव अभ्यास वाक्यनिर्माण अभ्यासं कुर्वन्तः स्युः इति अहं मन्ये। सबैजनाले अभ्यास गर्दै हुनुहुन्छ भन्ने मैले यो मानेको छु। सबैजना गर्दै हुनुहुन्छ नि? एवमेव ऐसमा। ऐसमा इत्युक्ते यो वर्ष। ऐसमा ऐसमः प्रमादी नाम संवत्सर अस्ति। अस्ति ऐसमा। ऐसमा अन्यत् किम् अस्ति? ऐसमः कोरोना महामारी संप्राप्ता। ऐसमा वर्षे पौराणु विसूचिका वर्तते। परुत वर्षे भवान् कुत्र आसीत्? परुत वर्षे पुहुर परुत वर्षे अहम् गृहे आसीत्। आसम् परुत वर्षे अहम् गृहे आसम्। परुत वर्षे अहम् काष्ठमण्डपे आसम्। परुत वर्षे अहम् इलामनगरे आसम्। परुत वर्षे अहम् विराटनगरे आसम्। एवमेव परुत इत्युक्ते परुत पुहोर परार इत्यस्य अर्थे परारी इति शब्दः चलति। परारी परारी वर्षे भवान् कुत्र आसीत्? परारी वर्षे अपि काष्ठमण्डपे आसम्। आसम् परारी वर्षे अहम् काष्ठमण्डपे आसम्। एवमेव सायं प्रातः सायं साँझ सायम् इत्यस्य वाक्यनिर्माणं करोति। पुष्पः कुत्र पुष्पिता वर्तते? उच्चार्यतां भो सायम्। अहम् अत्रैव अस्मि। केवलं श्रुत्वा न भवति। उच्यतां सायम् निषेधाज्ञाया समये सायंकाले अपि बहिर्गन्तुं न शक्यते। निषेधसमये बहिर्गन्तुं न शक्यते। सायम् अन्यत् किं भवति? न भवति इत्युक्ते भवति सायं किं भवति? अन्यत् सायंकाले पठनकार्यं न भवति। दीपं प्रज्वालनं भवति। प्रज्वलनकार्यं भवति। गृहिणी सायं दीपप्रज्वालनं करोति। सायम् अन्यत् किं भवति? गृहस्वामी अपि करोति। प्रातः किं करोति? सा उच्यतां भवानी महोदय। प्रातः भवान् किं करोति? प्रातः पूजां करोमि। प्रातः पूजनं करोमि। प्रातः देवस्य पूजनं करोमि भवति। प्रातः देवस्य पूजनं करोमि। एवमेव शीघ्रम् इत्युक्ते छिटो शीघ्रं। तदनन्तरं लक्ष्मीशरण अधिकारी शीघ्रं। अस्तु अन्य कोऽपि वक्तुं कामयते? लक्ष्मीशरण अधिकारी महाभागा वक्तुं कामयते। मम अपेक्षया भवानी प्रसाद महोदयः गुरवः संस्कृतं शीघ्रं वदति। आम् यानं शीघ्रं धावति। अन्यत् किं शीघ्रं गच्छति? शीघ्रं धावति। शीघ्रं आकाशे उड्डीयते। वायु बहति। शीघ्रं बहति। जलं शीघ्रं प्रवहति। एवमेव तथा दिवा इत्युक्ते दिवा
कोरोनाया जीवाणु च शीघ्रं संक्रमणं करोति शीघ्रं संक्रमते आम शीघ्रं प्रसरति दिवाकाले शयन कार्यं न भवति दिवा शयनं नोचितं दिवा शयनं उचितं न भवति नक्तं रात्रौ रात्रौ नक्तं इत्युक्ते रात्रौ लक्ष्मी शरण महोदय उच्चतां रात्रौ अन्यत्र वेदः न पठनीय नक्तं वेदः न पठनीयः ननक्तं न भुक्तं प्रब्रुयात् ब्रह्मराशि इति उक्तं वर्तते अतः नक्तं वेदाध्ययनं नैव कर्तव्यम् अस्तु बहुधा देरजशो नेपालीमा एतादृशाः शब्दाः वर्तन्ते बहुधा देरजशो धेरै जसो गरेर बहुधा बहुधा इत्यस्य अभ्यासं कुर्म बहुधा भवतः स्वरः अल्पस्वरः सञ्जातः अत्र ध्वनिः सम्यक्तया न श्रूयते ध्वनिः सम्यक् नास्ति नेपालीया जनाः बहुधा तण्डुलं खादन्ति रोटिकां न खादन्ति रोटिकां न खादन्ति छात्राः बहुधा विद्यार्थिनः बहुधा पठन्ति दूरवाणीं अपि चालयन्ति किं चालयन्ति दूरवाणीं चालयन्ति अस्तु दूरवाणीं चालयन्ति बहुधा अन्यत् किं किं भवति बहुधा पञ्चशः वाक्यानाम् उच्चारणं भवेत् तदा एव एषः प्रयासः सफलीभूतो भविष्यति सर्वे एव पञ्च पञ्च वाक्यानि सर्वे अपि वदन्तु अत एव तेन एव अत्र उपवेशनस्य फलं भवति सफला भवति नत्र नो चेत् उपवेशनं निष्फलमेव भवति यत्र यत्र यदा वाक्यनिर्माणम् अधिकाधिकं वाक्यनिर्माणं भवेत् तदा एव अस्माकम् उपस्थितिः अत्र सफलीभूतं भविष्यति कुमार सिग्देल् अपि वदतु वक्तुम् इच्छति चिरम् अस्तु चिरं चिरात् चिरेण चिराय चिरस्य एतानि अव्ययपदानि दीर्घकालार्थे प्रयुज्यते लामुसमये चिरम् इत्युक्ते लामुसमय चिरं चिरात् चिरेण एतानि पदानि स्वीकृत्य गृहीत्वा वाक्यनिर्माणं कुर्वन्तु सिग्देल कुमार सिग्देल उच्यताम् अहं चिरं जीवामि भवति अन्य अस्तु चिरं जीवितुम् इच्छामि चिरं जीवामि दीर्घकालं पर्यन्तं जीवामि तत्र नास्ति चिरात् चिरेण तस्मिन्नेव अर्थे महामारी काले यः गृहात् बहिर्न गच्छति सः चिरं जीवति अस्तु इदानीं कतिपयानि कतिपय इदानीं कतिपयस्थानवाचकानाम् अव्ययपदानाम् अभ्यासं कुर्मः वयं अत्र वसन्तकाप्ले महोदय या मम स्वरं शृणोति चेत् उत्थाय उपविशतु शयनं कृत्वा मास्तु अत्र अत्र इति पदं कृत्वा वाक्यनिर्माणं कुर्मः अत्र अत्र यहाँ
अत्र बसंत काफले महोदय ध्वनि यंत्रम समुद्घाट्य वदतु। अनम्यूट करोतु। आम उच्चतम अत्र इति इति कृत्वा अस्तु। द्वितीय पुष्प अत्र अत्र अहम अत्र शयनं करोमि। अहम अहम अत्र उपविश्यामि। अहम अत्र इदानीं उपविशामि। वार्तालापं कर उपविश्य उपविश्य अस्तु। उपविशामि अहम। अहम अत्र उपविशामि। अहम अत्र उप लक्ष्मी शरणं उपविशित्वा लक्ष्मी शरण महोदय मां श्रुणोति। न श्रुणोति अस्तु। पुष्पा श्रुणोति यत्र अहम् अत्र उपविशित्वा संस्कृत संभाषणं करोमि। उपविश्य उपविशित्वा इति न भवति, उपविश्य इति भवति। उपविश्य उपविश्य संस्कृत संभाषणं करोमि। यत्र तत्र इति कृत्वा वाक्य निर्माणं स्यात्। कुमार श्रुणोति। आम् अहं श्रुणोमि। अहं यत्र तत्र परिभ्रमामि। यत्र तत्र परिभ्रमामि। यत्र तत्र इत्युक्ते क अर्थः इष्टः स्यात्। जहां तहीं जता ततै जहां कहीं जहां तहीं जता शुके यत्र तत्र यत्र तत्र भ्रमति। यत्र तत्र यत्र तत्र भ्रमति। यत्र तत्र अन्यत् किं किं भवति। यत्र तत्र सर्वत्र। यत्र तत्र इदानीं यत्र तत्र सर्वत्र अंधकार अस्ति। यत्र तत्र सर्वत्र कुरुणाणोः भयम् अस्ति। भैरसः कुरुणाणुः विशुचिका वर्तते। विशुचिकायाः भयम् अस्ति। विशुचिका भयम् अस्ति। कुत्र भयरहितं स्थानं स्यात्। कुत्र भयरहितं स्थानं अस्ति। कुत्र कुत्र इत्युक्ते अत्र मन्दिरं कुत्र भयरहितं कहाँ। अफ्रीका देशः भयरहितं स्थानं अस्ति। अमेरिका अफ्रीका देशे न नेपाल। कुत्र भयरहितं स्थानं नास्ति भन्न पर्यो अफ्रिका। कुत्र क्वा च द्वौ अपि समानार्थौ। कुत्र क्वा कुत्र क्वा एवमेव एकत्र एकत्र एकातिर एक ठाउँमा भन्ने अर्थमा एकातिर एकत्र एकत्र इति कृत्वा वाक्य निर्माणं स्यात्। एकत्र ये संस्कृत अध्ययन कर्तुं संस्कृत प्रशिक्षणार्थं आगच्छन्ति तेभ्यः एकत्रं एकत्र करणीयम्। एकत्र आनेतव्यम्। आनेतव्यम् सर्वत्र। इदानीं सर्वत्र भय एव अस्ति। सर्वत्र अंधकार अस्ति। इदानीं सर्वत्र प्रकाश अस्ति। एवमेव इदानीं सर्वत्र संस्कृत प्रचारस्य जिज्ञासा वर्तते अस्ति। अन्यत्र किं किम् अस्ति। सर्वत्र संस्कृत संभाषणस्य आवश्यकता वर्तते वर्तते। आम् अन्यत्र अन्यत्र किं किं वर्तते। इदानीं सर्वत्र संस्कृत संभाषणस्य आम् अन्यत्र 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 अपि संस्कृत संभाषणस्य शिविर आवश्यकता वर्तते। अन्यत्र अपि संस्कृत शिक्षणस्य आवश्यकता वर्तते। संस्कृत संभाषणं वर्तते। संभाषणस्य आवश्यकता वर्तते। संस्कृत संभाषणस्य सौविध्यम् अन्यत्र नास्ति।
नास्ति अस्तु उत्तमम् उभयत्र उभयत्र इत्युक्ते दुवैतिर उभयत्र उभयत्र इति कृत्वा वाक्यनिर्माणं स्यात् दुवैतिर नेपालस्य दक्षिणे उत्तरे च भारतः चीनराष्ट्रौ स्तः द्वौ देशौ स्तः नेपालस्य उभयत्र उभयत्र इह यहाँ संस्कृत पठनेन इह लोके परत्र च गतिम गतिमुक्तिम लभते गतिमुक्तिम लभते जना वाक्य निर्माण वाक्य अभ्यास अंतःकरणं शुद्धं आवश्यकं वर्तते प्रकोष्ठस्य अन्तः आवश्यकम् गृहस्य अन्तः मन्दिरं वर्तते देवमन्दिरं भगवतः विग्रह वर्तते बहिः बहिः किम् अस्ति गृहात् बहिः उपवनम् अस्ति वृक्षः अस्ति अन्तरा अन्तरा इति अन्तरा इत्यस्य मध्ये बीचमा भन्ने अर्थमा अन्तरा अन्तरा अरुणं तमोरं च अन्तरा धनकुटा अस्ति एवमेव कृत्वा कुर्वन्तु वाक्यनिर्माणं स्यात् मेचि कनकयोः अन्तरा मम गृहम् अस्ति अस्ति उत्तमम् उत्तमम् उच्चै निचै उच्चै निचै हरानम् इतरिं च अन्तरा वनम् अस्ति वनम् अस्ति उत्तम उत्तम उच्चै निचै उच्चै माथि निचै तल अहम् उच्चै वदामि भवन्तः निचै शृण्वन्ति निचै अपि वदन्ति निचै शृणोति इत्युक्ते स कर्णेन किञ्चित् न्यून इति अर्थः अवगम्यते अतः निचै श्रवणम् इति मा स्यात् मदिरस्य कृते तत् तत् प्रचलनम् अस्ति तस्य शब्दस्य निचै श्रवणं यस्य भवति स बधिर इति अर्थः अवगम्य अध तल एवमेव उपरि माथि मम उपरि छदि अस्ति मम उपरि छदि अस्ति आसन्दस्य उपरि नेता उपविशति मम उपरि व्यञ्जनं व्यजनं भ्रमति व्यजनं भ्रमति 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 ऊर्ध्वं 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 माथि ऊर्ध्वम् इत्युक्ते पृथिव्याः ऊर्ध्वम् आकाशम् आकाशः वर्तते समया निकषा पार्श्वे एतानि अव्ययपदानि अत्र वर्तन्ते एते सह अत्र द्वितीया विभक्ति अपेक्षिता वर्तते समया निकषा पार्श्वे निकटे एतेषाम् अव्ययानां कृते द्वितीया विभक्ति अपेक्षिता वर्तते तेन सह वाक्यनिर्माणं स्यात् समया समया सन्निधौ ग्रामम् अस्ति ग्रामं समया ग्रामं निकषा ग्रामं समया वनम् अस्ति निकषा एवमेव पार्श्वे पार्श्वे इत्युक्ते षष्ठी अपि अत्र ग्रामस्य पार्श्वे इत्यपि स्यात् गृहस्य पार्श्वे विद्यालयम् अस्ति
विद्यालयः अस्ति विद्यालयः अस्ति अस्ति आराध्य मम पार्श्वे पार्श्वे मम पार्श्वे मित्रम अस्ति हां मम पार्श्वे मित्रम अस्ति मम पार्श्वे दूरवाणी अस्ति मम पार्श्वे दूरध्वनि अस्ति दूरवाणी अस्ति आराध मम पार्श्वे दूर पुस्तकम अस्ति हां आराध इत्यव्ययं वर्तते आराध इत्यव्ययस्य अव्ययेन सह पंचमी विभक्ति अपेक्षिता वर्तते अत्र आरात इति दूरे अर्थे निकटे अर्थे अपि आरात इति अव्ययम् वर्तते इत्यस्मिन् इत्यनयो आरात दूर समुपयो समीपयो इति अमरकोशः आरात वनात् आरात इति सिद्धान्तकौमुद्यं भवन्तः पठितवन्तः स्युः इति मन्ये आरात वनात् आरात वाक्य निर्माणं स्यात् रामात आराध जनकपुर नगरी रामात आराध जनकपुर नगरी वर्तते आसीत् एवमेव विद्यालयात् आराध अहम् आराध इतस्ततः न भ्रमाम इतस्ततः न भ्रमाम इतः अहम् इतः पृच्छामि ततः गच्छामि इतः इतः क कुत्र गच्छति इति वाक्यं वाक्यनिर्माणं स्यात् इतः सप्रपाणि नेपाल गुरवः अस्तोत्थापनं कृतवान् कृतवन्तः ओम् महोदयस्य उद्घाटनं स्यात् चक्रपाणि महोदयस्य ध्वनियन्त्रं समुद्घाट्य वक्तुं शक्नोति चक्रपाणि महोदय मां शृणोति नमो नमः नमो नमः इतः अहम् इतः कोरोनानगरम् आगमिष्यामि आगमिष्यामि कोरोनानन्तरम् इतः धरान्नगरम् आगमिष्यामि इदानीं कुत्र सन्ति भवन्तः इदानीं जापान नगरे अस्मि बुद्ध शान्ति गाँव पालिकायां शनिश्चरे शनिश्चरे बुधवारे अस्तु बुधवारे ततः इतः ततः ततः वाक्यनिर्माणं वाक्यस्य अभ्यासः स्यात् इति अत्र दिया ततः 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 यहाँबाट प्रचलति आम् इतः यहाँबाट ततः त्यहाँबाट इतस्ततः एताउति कोरोना संकटकाले इतस्ततः भ्रमणं न करणीयम् न करणीयम् कुतः कहाँबाट कस्मात् इत्यर्थे कुतः भवन्तः आगतः भवन्तः कुतः समागतः यतः यतः जहाँबाट सम्यक् भवति ततः प्रसारणं कुर्वन्तु ततः प्रसारणं कुर्वन्तु इतस्ततः इत्युक्ते यत्र तत्र इतस्ततः यथा तथा अत्र अस्तु इदानीम् अग्रे अग्रे पुरतः मम अग्रे दूरवाणी अस्ति मम अग्रे दूरवाणी अस्ति सङ्गणकयन्त्रं कस्य कस्य अग्रे अस्ति मम अग्रे सङ्गणकं मम अग्रे सङ्गणकयन्त्रं सङ्गणकयन्त्रं वर्तते मम अग्रे सङ्गणकयन्त्रं वर्तते अस्ति मम पुरतः लेखनी वर्तते अग्रे पुरतः समानार्थौ मम पुरतः ध्वनियन्त्रम् अस्ति अस्तु संस्कृतं पठित्वा ज्ञात्वा च अग्रे गच्छामः अग्रे गच्छामः अग्रे भवामः विश्वगुरवः भवामः संस्कृतं पठित्वा अग्रे गत्वा विश्वगुरवः भवामः अविता परिता अविता परिता अविता इत्युक्ते गृहस्य अवितः वनम् अस्ति अत्र गृहस्य परितः वृक्षाणि सन्ति अत्र द्वितीया विभक्ति अपेक्षिता वर्तते
अभिता परिता इत्यत्र द्वितीय विभक्ति अपेक्षिता वर्तते गृहम अभिता गृहम परिता गृहम परिता पुष्पवाटिका अस्ति गृहम परिता गृहस्य वाटिका वृक्षाः सन्ति आम गृहस्य इति परिता इति योगे अभिता परिता इति योगे द्वितीय विभक्ति अपेक्षिता वा अभिता परिता समया हा निकषा प्रतियोगेपि अग्रे अग्रे सर्पम दृष्ट्वा रात्रे गृहं गच्छन् अस्मि एकेन लिखितं युवराज भण्डारी महोदय अग्रे अग्रे सर्पम दृष्ट्वा रात्रे गृहं गच्छन् अस्मि अस्मि उत्तमम् अस्ति मया तत्र चेट् न दृष्टा वर्तते पश्चात् द्रक्ष्यामि इति कृत्वा अहम् अवलोकयन् अस्मि कतिपय रीतिवाचकानि अव्ययपदानि अत्र समुपस्थापितानि वर्तन्ते अस्मिन् पत्रे शनै नेत्रप्रसाद गुरोः कति अव्ययपदानि अत्र वर्तन्ते यदि बहूनि अव्ययपदानि सन्ति चेत् शीघ्रं शीघ्रम् अग्रे गम्यताम् यदि न्यूनानि एव सन्ति चेत् विस्तरतः पठितुं शक्यते आम् अस्तु रीतिवाचकानि इति अव्ययपदानि एतेन क्रियापदानां तत्र अवस्था इत्यादिकम् अत्र वर्तते शनै गच्छति शनै पठति शनै खादति इत्युक्ते शनै शब्दस्य प्रयोगः शनै विस्तारे इत्युक्ते एवमेव पुनः भूय मुहुः एतेषाम् अर्थः समान एव पुनः स पुनः पठति एकवारं पठति पुनः पठति इत्यस्य कृते पुनः पठति भूयः पठति मुहुः पठति मुहुः मिलिष्यामः पुनर्मिलामः एकवारं मिलितवन्तः पुनः यदा मिलितुम् इच्छन्ति तर्हि पुनर्मिलामः एवमेव यथा तथा एवमेव यथा तथा यथा रामः गच्छति यथा तथा श्याम अपि गच्छति एवमेव सहसा अकस्मात् अत्र यत् क्रियाविशेषणतया सहसा अकस्मात् इत्यादीनि अव्ययपदानि सन्ति एवमेव सम्यक् सम्यक् पठति राम्रो यस्तो अर्थमा असकृत् भन्नाले बारम्बार भन्ने अर्थमा असकृत् शब्द बारम्बार भन्ने अर्थमा असकृत् यो शब्दको पनि प्रयोग हुन्छ कथञ्चित् कथञ्चन कुनै समयमा यस्तो अर्थमा पनि यी अव्ययहरूको प्रयोग हुन्छ त्यस्तै गरेर अजस्रम निरन्तर अर्थमा चाहिँ अज अव्ययको पनि प्रयोग गरिएको छ अब यिनीहरूको अभ्यास गर्ने समय त हामीसँग अब थोर थोरै हुन्छ थुप्रै स्लाइडहरू त यहाँ मसँग 24-25 स्लाइडहरू थिए त्यसमध्येमा अब यो अहिले 8 नम्बरको मात्रै स्लाइड चल्दैछ त्यसले गर्दाखेरि म अलिकति अगाडि बढ्नुपर्ने भए जस्तो मैले बुझेँ एवमेव कतिपय परिमाणवाचकानि अव्ययपदानि अपि परिमाणं यावत् तावत् किञ्चित् यावत् तावत् इत्युक्ते यावत् इदानीं यावत् अत्र भवन्तः पठितवन्तः यतिखेरसम्म यति बेलासम्म यतिसम्म भन्ने अर्थमा यावत् तावत् यिनीहरूको किञ्चित् थोरै अर्थमा प्रकामम् अधिक अर्थमा प्रकामम् ददाति इच्छानुसार धेरै दिन्छ भन्ने अर्थमा प्रकामम् सामी आधा अर्थमा नाना ईषत् थोरै अलम यो पर्याप्त अर्थमा त्यस्तै गरेर केवलम भृशम भृशम भन्नाले बारम्बार भन्ने अर्थमा यी यस्ता अव्ययहरूको प्रयोग गरिन्छ मुख्यत संस्कृतको अभ्यास गर्नका लागि मैले अलिकति एकछिनमा नेपाली नै बोल्नुपर्ने हुन्छ होला संस्कृत भाषाको अभ्यास गर्नका निमित्त दिमागमा अर्थात् आफूसँग चाहिँ यी 7 ककारहरू जुन छन् यी बडा महत्त्वपूर्ण छन् यी सबै भाषामा यिनीहरूको अभ्यास गर्ने गरिन्छ यिनीहरूबाटै वाक्यको प्रश्नको निर्माण हुन्छ प्रश्नको निर्माण भइसकेपछि
अनि उत्तरहरू आउने गर्दछन्। किम, कुत्र, कति, कदा, कथम, किमर्थम, यी अब अङ्ग्रेजीमा पनि डब्लुएच क्वेसन भनिन्छन्, नेपालीमा सातवटा ककार, यस्ता खालका गरेर अनि भाषाको भाषा शिक्षणका निमित्त बडा महत्त्वपूर्ण मानिन्छन्। अनि यो अन्तिममा मैले अथ किम भन्ने यो अव्यय दिएको छु। अथ किम यी दुईवटा अव्यय भए पनि दुइटैको दुईवटा मिलेर एउटा अर्थ दिन्छन्। हो त, अनि यस्तो खालको जहाँनेरि प्रयोग गरिन्छ, हो त, अनि त्यसो भए के त भन्ने अर्थमा अथ किम यस्ता खालका अव्ययहरूको पनि प्रयोग गरिन्छ। अब संयोजकका रूपमा दुईटा वाक्यहरू जोड्नका निमित्त संयोजकार्थम च राम श्यामश्च गच्छत, राम तथा श्यामश्च गच्छत, यस्ता तथा तदा यिनीहरूका साथमा पनि यी वाक्य संयोजकका रूपमा पनि यी अभ्यासहरू यिनीहरू गर्न सकिन्छ। त्यस्तै गरेर सम्बन्ध बोधका बोधक अरू अव्ययहरू छन् जसले चाहिँ वाक्यमा एक अर्काको सम्बन्धलाई बताउने गर्दछन्। यावत, तावत, यिनी यस्ता खालका, पर्यन्त अनि अन्तरा, बिना, यो बिना, त्यो बिना भन्ने अर्थमा, यथा तथा, यस्ता खालका, अनि प्रत्युत, प्रत्युत भन्नाले विपरीत अर्थमा, पढ्न त पढ्दैन खेल्छ मात्रै भन्ने जस्तो जहाँनिर अर्थहरू यस्तो गर्दछन् गरिन्छ, जहाँ वाक्यको निर्माण हुन्छ, जहाँ वाक्य बोलिन्छ त्यस्तो अवस्थामा प्रत्युत। स न पठति, प्रत्युत ए पठन्ति, तान अपि विघ्नम करुवन्ति, विघ्नम करोति, यस्तो खालको चाहिँ विपरीत अर्थमा पनि प्रत्युत। अनि युगपत, युगपत भनेको एकैचोटि भन्ने अर्थमा, समन्ता चारैतिर भन्ने अर्थमा। अब त्यस्तै गरेर जब ये शब्द वक्तुम वक्तुः विस्मयम, वक्ता वक्तुः विस्मयम नैराश्यम घृणाम सुख दुःखादिकम हर्ष विस्मयादिकम भावम जनयु ते विस्मयादि पोदक पदेन समादृता भवन्ति ते गृह्यन्ते। अवसाद सूचकानि यथा हा अहा हा हा अहा इत्यादिनि पदानि अवसाद अवसाद दुःख सूचक, तथैव नैराश्य आश्चर्य सूचकानि अहो अहो कष्टम, अहो इत्थम संजातम, यस्तो भएको हो, त्यस्तो पो भएछ भन्ने अर्थमा निराश र आश्चर्य सूचकका रूपमा। अनि वत वत यी खेद अर्थमा पनि प्रयोग गरिएका छन्। वत र वत संस्कृतमा दुइटै ब पनि व पनि दुइटै वतका निमित्त चाहिँ प्रयोग गरिएको छ। यो वत अर्थ पनि वत अर्थ वत शब्द पनि वत शब्द पनि यी भिन्न छैनन्। एवमेव अनादर अनादरम सामान्य सूचकानि, अत्र टङ्कण दुष्टतया सूचकानि इत्युक्ते सुष्ठ इति सञ्जातम्, षष्ठ इति सञ्जातम् सूचकानि इति अस्ति अत्र। अनादर सामान्यतया अनादर सूचकानि अरे रे रे रे, एवमेव घृणाबोधकानि पदानि हा हन्त धिक् इत्यादिनि, यत्र घृणा धिक्कार छ यस्तो अर्थमा, हन्त खेदको विषय छ, हा यस्तो पो परेछ, यस्तो कष्ट पो परेछ भन्ने अर्थ, यस्ता आदि अर्थहरूमा। हर्षादि बोधक जो छन् साधु उत्तम, यस्ता अर्थमा चाहिँ साधु अतीव शोभनम, यस्ता खालका अव्ययहरूको पनि प्रयोग गरिन्छ। ए अत्र अब इदानीं निपातपदानां अव्ययपदानां च ज्ञानं विधाय इदानीम् अव्याय अव्ययीभावसमासेन निष्पन्नानि अपि अव्ययपदानि भवन्ति, यथा अधिहरि अव्ययं विभक्ति इति सूत्रद्वारा पाणिनीयव्याकरणे विहितानि अव्ययपदानि वर्तन्ते अव्ययीभावसमासेन निष्पन्नानि, तानि अपि अव्ययपदानि वर्तन्ते। यथा विभक्ति एव अर्थ सप्तम्यर्थे अधिहरि अधिस्त्री अधिस्त्री इत्युक्ते
स्त्रीषु अधिकृत्य कथा प्रवर्तते इति अधिस्त्री अधिहरि हरो इति अधिहरि केवलम विभक्ति अर्थमेव यत्र जनयेत यह शब्द तत्र अधिहरि अधिस्त्री इति एवमेव समीपार्थे उपकुम्भम उपकृष्णम इत्यादीनि पदानि एवमेव वर्तते समृद्ध्यादि अर्थेषु अपि तथैव अव्ययपदानि वर्तन्ते तेषामपि प्रयोगः अभ्यासः आवश्यको भवति एवमेव गत्युपसर्गसंज्ञा विशिष्टा अपि निपाताः भवन्ति ते उपसर्ग उपसर्गपदेन वयं पाणिनीयतन्त्रे गृहीतानि दृश्यन् गृहीताः वयं पश्यामः प्रापरा इत्यादयः निपाताः वर्तन्ते एवमेव गतिसंज्ञा मिश्रिताः अपि निपाताः वर्तन्ते ये उर्यादि चुडाचश्च साक्षात् प्रवृत्तिनि च इत्यादि सूत्रैः परिगणितानि बोधितानि अव्ययपदानि वर्तन्ते एतेषां निपातसंज्ञा भवन्ति निपातसंज्ञकत्वात् निपातसंज्ञकत्वात् एतानि पदानि अव्ययपदानि भवन्ति एतानि उरि उररि स्वीकारार्थे एतानि सन्ति अत्र उरि उररि उरीकृतम् उररीकृतम् इत्युक्ते स्वीकृतम् इति अस्ति वेदाध्ययने श्रौषट् बौषट् वषट् इत्यादि पदानां प्रयोगः भवति स्वाहा स्वधा इत्यादिकम् अपि इत्यादीनि अव्ययपदानि अपि गतिसंज्ञा मिश्रितत्वात् अव्ययपदानि वर्तन्ते एतानि एवमेव साक्षात् साक्षात् पश्यति मिथ्या वार्तां करोति चिंता करोति चिंता करोति एवमेव अर्थे इदानीम् अस्ति उरसीकृत्य मनसीकृत्य एतानि अपि अव्ययपदानि गतिसंज्ञक मिश्रित निपातः वर्तन्ते एवमेव तथा च पाणिनीय व्याकरणे कर्मप्रवचनीय संज्ञका निपातः अपि तत्र वर्तन्ते कर्मप्रवचनीय इत्युक्ते ये कर्म प्रोक्तवन्तः ते कर्म प्रवचनीय क्रियाविशेषद्योतका एते भवन्ति पाणिनीयतन्त्रे प्रादिषु उपसर्गेषु एकादश निपातः कर्मप्रवचनीय संज्ञां परिगणिता वर्तन्ते तथा वैदिक निपाताश्च एता लौकिकभाषायाम् अतिरिच्य वैदिक वैदिका निपाताश्च वर्तन्ते ते तानि पदानि च ते निपाताश्च वाजिशनीय प्रातिशाख्ये प्रसिद्धाः वर्तन्ते वा च किम् उचित् एतानि असत्यवचनानि निपातपदेन असत्यवचनानि सत्त्वम् इत्युक्ते द्रव्यं द्रव्यरहित असत्यवचनानि निपातपदानि वैदिकनिपातप्रसङ्गे अत्र वर्तन्ते तथा अत्र समयाभावात् कानिचन अव्ययपदानि अभ्यासद्वारा कानिचन अव्ययपदानि केवलं नाम्ना एव चर्चितानि एतावन्ति एव अव्ययपदानि सन्ति इत्थमेव पाणिनीयतन्त्रे संस्कृतभाषायाम् एतावन्ति एव अव्ययपदानि सन्ति इति नैव तादृक् अत्र विषयः एतद् नैव मन्तव्यम् अत्र केवलं संस्कृतं प्रवेशकर्तॄणां अधिजिज्ञासमानेभ्यः अत्र इत्थं लिखितं वर्तते संस्कृतं प्रति येषां जिज्ञासा वर्तते तेषां प्रति सरस्वतीविनोदं कर्तुं किञ्चित् ज्ञानं विधातुं किञ्चित् ज्ञातुं दिग्दर्शनमेव अत्र विहितं वर्तते।